ఓం శ్రీ గురుభ్యో నమః. హరిః ఓం. శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. గురుర్బ్రహ్మా గురుర్విష్ణు గురుర్దేవో మహేశ్వరः. గురు సాక్షాత్ పరబ్రహ్మ తస్మై శ్రీ గురవే నమః. సరస్వతి నమస్తుభ్యం వరదే కామరూపిణి विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा. अथ ध्यानम्. पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि. ओम नमो भगवते वासुदेवाय. ओम श्री कृष्णाय परब्रह्मणे नमः. अथ श्रीमन्नारायणीयं प्रथमं दशकं श्री भगवद्महिमानुवर्णनम्. सान्द्रानन्दावबोधात्मकं कमनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावत् भाति साक्षात् गुरुपवनपुरे हन्त भाग्यं जनानाम्. एवं दुर्लभ्य वस्तुन्यपि सुलभतया हस्तलब्धे यदन्यत् तन्वा वाचा धिया वा भजति बत जन क्षुद्रतैव स्फुटेयम्. एते तावद्वयन्तु स्थिरतर मनसा विश्वपीडापहत्यै निःशेषात्मनमेनं गुरुपवनपुराधीशमेवाश्रयामः. सत्त्वय्यत्तत्पराभ्याम् अपरिकलनतो निर्मलं तेन तावद्भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुशः श्रूयते व्यासवाक्यम्. तत्स्वच्छत्वात् यदाच्छादितपरसुखचिद्गर्भनिर्भासरूपं तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते. निष्कम्पे नित्यपूर्णे निरवधि परमानन्दपीयूषरूपे निर्लेनानेकमुक्तावलिसुभगत मे निर्मल ब्रह्मसिन्धौ कल्लोलोल्लासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा. कस्मानो निष्कलस्त्वं सकल इति वचस्त्वत्कलास्वेव भूमन्. निर्वापारोपे निष्कारणमज भजसे यत्क्रियामीक्षणाख्यां तेनैवोदेति लीना प्रकृतिरसति कल्पापि कल्पादिकाले. तस्या संशुद्धमंशं कमपि तमतिरोधायकं सत्त्वरूपं सत्त्वं धृत्वा दधासि स्वमहिमविभवा कुण्ठवैकुण्ठरूपम्. तत्ते प्रत्यग्यधाराधरललितकला यावलीकेलिकारं लावण्यस्यैकसारं सुकृतिजनदृशां पूर्णपुण्यावतारं. लक्ष्मी निःशङ्कलीला निलयनममृतस्यन्दसन्दोहमन्तः सिञ्चत्सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ. कष्टाते सृष्टिचेष्टा बहुतर भवखेदावहा जीवभाजाम्. इत्येवं पूर्वमालोचितमजितमया नैव मद्याभिजाने. नो जिज्जीवः कथौ वा मधुरतरमिदं त्वद्वपुश्चिद्रसार्द्रं नेत्रैः श्रोत्रैश्च पीत्वा परमरससुधाम्भोधिपूरे रमेरन्. नम्राणां सन्निधत्ते सततमपि पुरस्तैरन्नभ्यर्थितानप्यर्थान् कामानजस्रं वितरति परमानन्दसान्द्रां गतिं च.
इत्थन्निःशेषलभ्यो निरवधिकफलः पारिजातो हरे त्वं क्षुद्रन्तं शक्रवाटी द्रुममभिलषति व्यर्थमर्त्यव्रजोऽयम् कारुण्यात् काममन्यन् ददति खलु परे स्वात्मदस्त्वौ विशेषात् ऐश्वर्यादीशतेऽन्ये जगति परजने स्वात्मनोऽपीश्वरस्त्वम् त्वय्युच्चैरारमन्ति प्रतिपदमधुरे चेतनास्फीतभाग्याः त्वञ्चात्मा राम एवत्यतुलगुणगणाधारशौरे नमस्ते ऐश्वर्यं शङ्करादीश्वर विनियमनं विश्वतेजोहराणां तेजःसंहारि वीर्यं विमलमपि यशो निःस्पृहैश्चोपगीतम् अङ्गासङ्गा सदा श्रीरखिल विदसि न क्वापि ते सङ्गवार्त तत्त्वातागारवासिन् मुरहर भगवच्छब्दमुख्याश्रयोऽसि इति श्रीमन्नारायणीये श्रीभगवन्महिमानुवर्णन नाम प्रथमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ द्वितीयं दशकं श्रीभगवद्रूपवर्णनम् सूर्यस्पर्धिकिरीटमूर्ध्वतिलकप्रोद्भासि फालान्तरम् कारुण्याकुलनेत्रमार्द्रहसितोल्लासं सुनासापुटम् गण्डोद्यन्मकराभकुण्डलयुगं कण्ठोज्ज्वलत्कौस्तुभम् त्वद्रूपौ वनमाल्यहारपटल श्रीवत्सदीप्रं भजे केयूराङ्गदकङ्कणोत्तममहारत्नाङ्गुलीयाङ्कित श्रीमद्बाहुचतुष्कसङ्गतगदा शङ्कारि पङ्केरुहाम् काञ्चित् काञ्चन काञ्चिलाचितलसत्पीताम्बरालम्बिनी आलम्बे विमलाम्बुजद्युतिपदां मूर्तिं तवार्थिच्छिदम् यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यदुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोपाश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो तत्तादृङ्मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मये सा देवी परमोत्सुका चिरतरन्नास्ते स्वभक्तेष्वपि तेनास्यापत कष्टमच्युत विभो त्वद्रूपमानोज्ञक प्रेमस्थैर्यमयाद चापलबला चापल्यवार्तोदभूत् लक्ष्मी सावकरामणीयकहतैवेयं परेष्वस्थिरेत्यस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते ये त्वद्ध्यानगुणानुकीर्तनरसासक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयितप्रस्तावदत्तादरा एवं भूतमनोज्ञतानवसुधा निष्यन्दसन्दोहनम् त्वद्रूपं परचिद्रसायनमयं चेतोहरं शृण्वताम् सद्य प्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गकम् व्यासिच्छत्यपि शीतबाष्पविसरैरानन्दमूर्छोद्भवैः एवं भूततया हि भक्त्यभिहितो योगः स योगद्वयात् कर्म ज्ञानमयाद् भृशोत्तमतरो योगीश्वरैर्गीयते सौन्दर्यैकरसात्मते त्वयि खलु प्रेमप्रकर्षात्मिका भक्तिर्निःश्रममेव विश्वपुरुषैः लभ्या रमावल्लभ निष्कामन्नियतस्वधर्मचरणैः यत्कर्म योगाभिधम् तद्दूरेत्यपलै यदौपनिषत् ज्ञानोपलभ्यं पुनः तत्तव्यक्ततया सुदुर्गमतरं चित्तस्य तस्माद्विभो
त्वत्प्रेमात्मक भक्तिरेव सततं स्वादीयसी श्रेयसी। अत्यायासकराणि कर्मपटलान्याचर्य निर्यन्मलाः बोधे भक्तिपथे तवाप्युचिततामा यान्ति किं तावत्। क्लिष्टा वा तर्कपते परन्तव वपुर्ब्रह्माख्यमन्ये पुनः चित्ताद्रत्वमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः। त्वद्भक्तिस्तु कथारसामृतझरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीमक्लेशतस्तन्वते सद्यः सिद्धिकरी जयत्ययि विभो सैवास्तु मे त्वत्पदप्रेम प्रौढिरसाद्रतादृततरं वातालयाधीश्वर। इति श्रीमन्नारायणीये श्रीभगवद्रूपवर्णनं नाम द्वितीयं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। तृतीयं दशकं भक्तस्वरूपवर्णनं भक्तिप्रार्थनाञ्च। पठन्तो नामानि प्रमदभरसिन्धौ निपतिताः स्मरन्तो रूपन्ते वरद कथयन्तो गुणकथाः चरन्तो ये भक्तास्त्वयि खलु रमन्ते परममून् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् गदक्लिष्टं कष्टं तव चरणसेवारसभरेऽप्यनासक्तं चित्तं भवति बत विष्णो कुरु दयाम्। भवत्पादाम्भोजस्मरणरसिको नाम निवहान् अहं गायं कुहचन विवत्स्यामि विजने कृपा ते जाता चेत् किमिव न हि लभ्यन्तनुभृताम् मदीयक्लेशौघप्रशमनदशा नाम कियती न के लोकेऽस्मिन्न निशमयि शोकाभिरहिताः भवद्भक्ता मुक्ताः सुखगतिमसक्ता विदधते मुनिप्रौढारूढ जगति खलु गूढात्मगतयः भवत्पादाम्भोजस्मरणविरुजो नारदमुखाः चरन्तीश स्वैरं सततपरिनिर्भातपरचित् सदानन्दाद्वैत प्रसरपरिमग्नाः किमपरम्। भवद्भक्तिस्पीता भवतु मम सैव प्रशमये अशेषक्लेशो घन्न खलु हृदि सन्देहकणिका न चेद्वासस्योक्तिस्तव च वचनन्नैगमवचः भवेन्मिथ्यारथ्या पुरुषवचनप्रायमखिलम् भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमाप्यारूढा चेत् अखिल परिताप प्रशमनी पुनश्चान्ते स्वान्ते विमल परिबोधोदयमिलन् महानन्दाद्वैतन् दिशति किमतः प्रार्थयमपरम् विधूय क्लेशान् मे कुरु चरणयुग्मन् धृतरसं भवत्क्षेत्रप्राप्तौ करमपि च ते पूजनविधौ भवन्मूर्त्या लोके नयनमतते पादतुलसी परिघ्राणे घ्राणं श्रवणमपि ते चारुचरिते प्रभुत्ताधिव्याधिप्रसवचलिते मामकर्दि त्वदीयन्तद्रूपं परमसि कचिद्रूपमुदीयात् उदञ्चन्द्रोमाञ्चो गलित बहुहर्षाश्रुनिवहः यथा विस्मर्यासं दुरुपशमपीडा परिभवान् मरुद्गेहाधीश त्वयि खलु पराञ्चोऽपि सुखिनः भवत्स्नेहे सोऽहं सुबहु परितप्ये च किमिदम् अकीर्तिस्ते मा भूत् वरद गदभारं प्रशमयन्
भवद्भक्तोत्तंसं झटिति कुरु माङ्कं सदमन किमुक्तैर्भूयोभिस्तव हि करुणा यावदुदीयात् अहं तावद्देव प्रहितविविधार्थप्रलपितः पुरः क्लृप्ते पादे वरद तव नेष्यामि दिवसान् यथाशक्ति व्यक्तन्नतिनुतिनिषेवा विरचयन् इति श्रीमन्नारायणीये भक्तस्वरूपवर्णनं भक्तिप्रार्थनाञ्चेति तृतीयं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ चतुर्थं दशकम् अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं च। कल्यतामुमकुरुष्व तावतीं कल्यते भवदुपासनय्यया स्पष्टमष्टविधयोगचर्यया पुष्टया श्रुतव तुष्टिमाप्नुयाम् ब्रह्मचर्यदृढतादिभिर्यमैराप्लवादिनियमैश्च पाविताः कुर्महे दृढममी सुखासनं पङ्कजाद्यमपि वा भवत्पराः तारमन्तरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयादतापहृत्यास्महे भवदुपासनोन्मुखाः अस्फुटेव पुषिते प्रयत्नतः धारये मधिषणा मुहुर्मुहुः तेन भक्तिरसमन्त्रराद्रतामुद्वहेम भवदङ्घ्रिचिन्तकाः विस्फुटावयवभेदसुन्दरं तत्त्वद्वपुः सुचिरशीलनावशात् आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरस्तात्पदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन् मधुरतारुतात्मना सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयि तेव भासते तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रितः पुनरतः परिच्युता आरभे महि च धारणादिकम् इत्थमभ्यसन निर्भरो लसत् त्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलिताङ्गताः सञ्चरेम शुकनारदादिवत् त्वत्समाधिविजयेतु यः पुनर्मङ्क्षुमोक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाश्रयैरुन्नयत्यज सुषुम्नया शनैः लिङ्गदेहमपि सन्त्यजन्नतः लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीतुमूर्धतः सार्धमेव कर्णैर्निरीयते अग्निवासरवलक्षपक्षगैरुत्तरायणाजुषा च दैवतैः प्रापितो रविपदं भवत्परः मोदवान् ध्रुवपदान्तमीयते आस्थितोतमहरालये यदा शेषवक्त्रदहनोष्मणार्द्यते ईयते भवदुपाश्रयस्तदा वेदसः पदमतः पुरैव वा तत्र वा तव पदेऽथवा वसन् प्राकृतौ प्रलययेति मुक्ततां स्वेच्छया खलु पुरा विमुच्यते संविभिद्य जगदण्डमोजसा तस्य चक्षिति पयोमहो निलद्यौ महत्प्रकृतिसप्तकावृतीः तत्तदात्मकतया विशन् सुखी याति ते पदमनावृतौ विभो अर्चिरादिगतिमीदृशि व्रजन् विच्युतिन्न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयानुच्चरन्तमनिलेश पाहि माम् इति श्रीमन्नारायणीये अष्टाङ्गयोगवर्णनं नाम योगसिद्धिवर्णनं चेति चतुर्थं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ पञ्चमं दशकं विराट् पुरुषोत्पत्तिवर्णनम्।
व्यक्ताव्यक्तमिदन्न किञ्चिदभवत् प्राक् प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्या लयम् नो मृत्युश्च तदामृतं च समभून्नाहोन्न रात्रे स्थितिः तत्रैकस्त्वमशिष्यता किल परानन्दप्रकाशात्मना कालः कर्म गुणाश्च जीवनिवहा विश्वं च कार्यविभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनतामाययुः तेषान्नैव वदन्त्यसत्त्वमयि भोः शक्त्यात्मना तिष्ठता नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः एवच्चद्विपरार्धकालविगता वीक्षांसि सृक्षात्मिका बिभ्राणे त्वयि चुक्षुभे त्रिभुवने भावाय माया स्वयं मायातः खलु कालशक्तिरखिल दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुस्तस्या सहायक्रियाम् माया सन्निहितो प्रविष्ट वपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिता च भवता सञ्चोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजद्योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानः स्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमित्युद्बोधनिष्पादकः चक्रेऽस्मिन् स विकल्पबोधकमहन् त्वत्तं महान् खल्वसो सम्पुष्टिं त्रिगुणैस्तमोति बहुलं विष्णो भवत्प्रेरणात् सोऽहं च त्रिगुणक्रमा त्रिविधता मासाद्य वैकारिकः भूयस्तेजस तामसाविति भवान्नाद्येन सत्त्वात्मना देवानिन्द्रियमानिनो कृतदिश वार्तार्कपाशश्विनः वह्नेन्द्राच्युतमित्रकान् विदुविधि श्रीरुद्रशारीरकान् भूमन्मानसबुद्ध्यहङ्कृतिमिलच्चित्ताख्यवृत्त्यान्वितं तच्चान्तःकरणविभो तव बलात् सत्त्वांश एवासृजत् जातश्चैजसतशो दशेन्द्रियगणस्तत्तामासांशुत्पन्नः तन्मात्रन्नभसो मरुत्पुरपते शब्दो जनि त्वद्बलात् शब्दाद्व्योम ततः ससर्जित विभो स्पर्शन् ततो मारुतं तस्माद्रूपमतो महोत चरसं तोयं च गन्धं महे एवं माधव पूर्वपूर्वकलनादाद्यद्य धर्मान्वितं भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् ये ते भूतगणास्ततेन्द्रियगणा देवाश्च जाताः पृथक् नोषे भुवनाण्डनिर्मितिविधौ देवैरमेभिस्तदा त्वन्नानाविधसूक्तिभिर्नतगुणा त्वत्पात्यमुन्याविशन् चेष्टाशक्तिमुदीर्य तानि घटयन् हैरण्यमण्डौ व्यधाः अण्डं तत्खलु पूर्वसृष्टसलिले तिष्ठत्सहस्रं समाः निर्बन्धन्न कृताश्चतुर्दश जगद्रूपविराडाह्वयम् साहस्रैकरपादमूर्ध्वनिवहै निःशेष जीवात्मकः निर्भातोऽसि मरुत्पुराधिपसमां त्रायस्व सर्वामयात् इति श्रीमन्नारायणीये विराट पुरुषोत्पत्ति वर्णन नाम पंचमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अथ षष्ठं दशकं विराट देहस्य जगदात्मत्ववर्णनम्।
एवं चतुर्दश जगन्मयताङ्गतस्य पातालयमीश तव पादतलौ वदन्ति पादोर्ध्वदेशमपि देवरसातलन्ते गुल्फद्धयं खलु महातलमद्भुतात्मन् जङ्घे तलातलमथो सुतलं च जानो किञ्चोरुभागा युगलौ वितालतले द्वे शोणे तलं जगनमम्बरमङ्गनाभिः वक्षश्च शक्रनिलयस्तव चक्रपाणे ग्रीवामहस्तव मुखं च जनस्तपस्तु पालां शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैर्पैर्निर्बद्धवपुषे भगवन्नमस्ते त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्द छन्दांसि केशवघनास्तव केशपाशाः उल्लासि चिल्लियुगलं द्रुहिणस्य गेहं पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे निःशेष विश्वरचना च कटाक्षमोक्षः कर्णौ दिशोऽश्वियुगलं तव नासिके द्वे लोभत्रपे च भगवन् अधरोत्तरोष्टौ तारागणश्च दशनाशमनश्च दंष्ट्र मायाविलासहसितं श्वसितं समीरः जिह्वाजलौ वचनमेष शकुन्तपङ्क्तिः सिद्धादयस्वरगणा मुखरन्ध्रमग्निः देवाभुजस्तनयुगन् धर्मदेवः पृष्टं त्वधर्म इह देव मनःसुधांशुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष कुक्षिः समुद्रनिवहा वसनन्तु सन्ध्ये शेफः प्रजाप्रतिरसौ वृषणौ च मित्रः श्रोणिस्थलं मृगगणा पदयोर्नखास्ते अस्त्युष्ट्रसन्धैव मुखागमनन्तु कालः विप्रादिवर्णभवनौ वदनाब्जबाहुच्चारुरुयुग्मचरणं करुणाम्बुदे ते संसारचक्रमयि चक्रधर क्रियास्ते वीर्यं महासुरगुणोऽस्ति कुलानि शैलाः नाड्या सरित्सामुदयश्चररोमा जीयादिदौ वपुर्निर्वचनमीय वचनीयमीश जगन्मयवपुस्तव कर्म भाजां कर्मावसानसमये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मने ते वातालयाधिपनमोऽस्तु निरुन्धिरोगान् इति श्रीमन्नारायणीये विराट्देहस्य जगदात्मकवर्णनं नाम षष्ठं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अथ सप्तमं दशकं हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं च एवं देव चतुर्दशात्मक जगद्रूपेण जातः पुनः तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्यजीवात्मकं यो भुस्फीतरजो विकार विकसन्नानासिसृक्षारसः सोऽयौ विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयं बोधं कल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्थिवान् तावत् त्वं जगतां पते तपतपेत्येवं हि वैहायसि वाणी मे नमशिश्रवा श्रुतिसुखां कुर्वः सन्तपः प्रेरणाम् कोऽसौ मामवदत् पुमानिति जलापूर्णे जगन्मण्डले दिक्षुद्वीक्ष्य किमप्यनेक्षितवता वाक्यार्थमुत्पश्यत दिव्यवर्षसहस्रमात तपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयौ वैकुण्ठमेकाद्भुतम् माया यत्र कदापि नो विकुरुते भाते जगद्भ्यो बहिः
शोकक्रोधविमोहसाध्वसमुखा भावास्तु दूरङ्गताः सान्द्रानन्दझरी च यत्र परमज्योतिः प्रकाशात्मके तत्ते धाम विभावितौ विजयते वैकुण्ठरूपौ विभो यस्मिन्नाम चतुर्भुजा हरिमणिश्यामा वदात्वतिशः नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः भक्तिप्राप्त तथा विधोन्नतपदा दीव्यन्ति दिव्या जनाः तत्ते धाम निरस्त सर्वशमलौ वैकुण्ठरूपं जयेत् नानादिव्यवधू जनैरभिवृता विद्युल्लता तुल्यया विश्वोन्मादन्नहृद्यगात्रलतया विद्योतिता शान्तरा त्वत्पादाम्बुजसौरभैककुतुका लक्ष्मीः स्वयल्लक्ष्यते यस्मिन् विस्मयनीय दिव्यविभवं तत्ते पदं देहि मे तत्रैवं प्रदिदर्शिते निजपदे रत्नासनाध्यासितं भास्वत्कोटिलसत्किरीटकटकद्याकल्पदे प्राकृति श्रीवत्साङ्कितमातकौस्तुभमणिछायारुणं विश्वेशं तव रूपमैक्षत विधिस्तत्ते विभो भातु मे कालाम्भोदकलाय कोमलरुचि चक्रेण चक्रन्दिशाम् आवृण्वानमुदारमन्दहसितस्यन्दप्रसन्नाननम् राजत्कम्बुगदारि पङ्कजधर श्रीमद्भुजामण्डलम् स्रष्टुस्तुष्टिकरौ वपुस्तव विभो मद्रोगमुद्वासयेत् दृष्ट्वा संवृतसम्भ्रमः कमलभूतस्त्वत्पादपाथोरुहे हर्षावेशवशौ वदो निपतितः प्रीत्या कृतार्थी भवन् जानास्येव मनीषितं मम विभो ज्ञानं तदा पादय द्वैताद्वैतभवत्स्वरूप परमित्यच्चष्टतं त्वां भजे आताम्रे चरणे विनम्रमततं हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिभिर्बन्धोऽपि सञ्जायते इत्याभाष्य गिरिं प्रतोष्य नितरां तच्चित्तगूढस्वयं सृष्टौ तं समुदैर्यस्य भगवन्नुल्लासयो लाघता इति श्रीमन्नारायणीये हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं चेति सप्तमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ अष्टमं दशकं प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं च एवं तावत् प्राकृतप्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्धजन्म ब्रह्मा भूयस्तत्त्व एवाप्यवेदान् सृष्टिचक्रे पूर्वकल्पोपमाना सोऽयं चतुर्युगसहस्रमितान्यहानितावन्मिताश्च रजनिर्बहुशो निनाय निद्रात्यसौ त्वयि निलीय समं स्पसृष्टैः नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् अस्मादृशां पुनरर्मुखकृत्य तुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राग्ब्राह्मकल्पजनुषां च परायुषां तु सुप्तप्रबोधनसमास्ति तदापि सृष्टिः पञ्चाशदब्धमधुना स्ववयोर्ध्वरूपम् एकं परार्धमतिवृत्य हि वर्ततेऽसौ तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चादिनावतरणे च भवद्विलासान् दिनावसाने तसरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलिल्ये जगन्ति च त्वज्जठरं समीयुः
तदेदमे कारणनवमास विश्वम् तवैव वेशे फणिराजिशेषे जलैकशेषे भुवने स्म शेषे आनन्दसान्द्रनुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादिशताखिलादौ त्वया प्रसुप्तं परिसुप्तशक्तिव्रजेन तत्राखिलजीवधाम्ना चतुर्युगानां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथमप्रबुद्ध प्राबोधय त्वां किल विश्वनाथ विबुध्य च त्वां जलगर्भशायिन् विलोक्य लोकानखिलान् प्रलीना तेष्वेव सूक्ष्मतया निजान्तस्थितेषु विश्वेषु ददाथ दृष्टिम् तत्तस्वदीयदयिनाभिरन्ध्रातुन्दञ्चितं किञ्चन दिव्यपद्मं निलीननिःशेषपदार्थमालः सङ्क्षेपरूपं मुकुलायमानम् तदेददम्भोरुह कुड्मलन्ते कलेवरातोयपथे प्ररूढम् बहिर्निरीतं परितः सुरद्भिः स्वधामभिर्ध्वान्तमलन्यकृन्तत् सम्फुल्लपत्रे नितरा विचित्रे तस्मिन् भवद्भिर्यधृते सरोजे सपद्मजन्मा विधिराविरासे स्वयं प्रबुद्धा किल वेदराशिः अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थपितपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धि वातालयवास विष्णो इति श्रीमन्नारायणीये प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं चेति अष्टमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ नवमं दशकं जगत्सृष्टिवर्णनम् स्थितः स कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतस्त्विदिदम्बुदावुदितमित्यनालोकयन् तदीक्षणकुतूहलात् प्रतिदिशौ विवृत्ताननः चतुर्वदनतामगाद्विकसदष्टदृष्ट्यम्बुजाम् महार्णवविघूर्णितं कमलमेव तत्केवलं विलोक्य तदुपाश्रयन् तव तनुं तु नालोकयन् क एष कमलोदरे महति निस्सहायो ह्यहं कुतस्त्विदिदमम्बुजं समजनेति चिन्तामगात् अमुष्यै सरोरुः किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नालरन्ध्रनध्वना स्वयोगबलविद्यया समरूढवान् प्रौढधीः त्वदीयमतिमोहनं न तु कलेबरं दृष्टवान् ततः सकलनालिका विवरमार्गगो मार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिषण्ण एकाग्रधीः समाधिबलमादधे भवदनुग्रहैकाग्रहे शतेन परिवत्सरे दृढसमाधिबन्धोलसत्प्रबोधविशदीकृतः स खलु पद्मिनी सम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा व्यचष्ट परितुष्टधिभुजगभोगभागाश्रयम् किरीटमकुटोललसत्कटकहार केयूरयुङ्मणिस्फुरितमेखलं सुपरिवेदपीताम्बरम् कलाय कुसुमप्रभङ्गलतोललसत्कौस्तुभं वपुस्तदयि भावये कमलजन्मने दर्शितम् श्रुतिप्रकरदर्शित प्रचुर वैभव श्रीपते हरे जय जय प्रभो पदमुपैषि दिष्ट्या दृशोः
कुरुष्व धियमाशु मे भुवन निर्मितौ कर्मठाम् इति द्रुहिण वर्णित स्वगुण बंहिमा पाहि माम् लभस्व भुवनत्रयी रचन दक्षतामक्षताम् गृहाण मदनुग्रहं कुरु तपश्च भूयो विधे भवत्तखिल साधने मयि च भक्तिरत्युत्कटेत्युदीर्य गिरमादधा मुदित चेतसौ वेधसम् शतं क्रतस्तपस्ताक् सकलु दिव्य संवत्सरान् अवाप्य च तपोबलं मतिबलं च पूर्वाधिकम् उदीक्ष्य किल कम्पितं पयसि पङ्कजौ वायुना भवद्बल विजम्बित पवनपाथसि पीतवान् तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रववृते प्रजा निर्मितौ तथा विदा कृपभरो गुरुमरुत्पुराधीश्वर त्वमाशु परिपाहि मां गुरुदयोक्षितैरीक्षितैः इति श्रीमन्नारायणीये जगत्सृष्टिवर्णनं नाम नवमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ दशमं दशकं सृष्टिवैविध्यवर्णनम् वैकुण्ठवर्धित बलोऽथ भवत्प्रसादातम्भोजयो निरसृजित् किल जीवदेहान् स्थासूनिभूरुहमयाणि तथा तिरश्चाम् जातिर्मनुष्यनिवहानपि देवभेदान् मिथ्याग्रहास्मि मतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां सृष्ट्वा उद्धामतामसपदार्थविधानदूनः तेने त्वदीयचरणस्मरणौ विशुद्ध्यै तावत् ससर्ज मनसा सनकं सनन्दं भूयः सनातनमुनिं च सनत्कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वद्बाधभक्तिरसिका जगृहुर्न वाणे तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनिमृडो भवदेकदेशः नामानि मे कुरु पदानि च विरिञ्चेत्यादौ रुरोध किल तेन स रुद्रनाम एकादशाह्वयतया च विभिन्नरूपं रुद्रौ विधाय दयिता वनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजा विरचनाय च सादरन्तम् रुद्राभिस्पष्टभयदाकृति रुद्रसङ्घः सम्पूर्यमाण भुवनत्रयभीतचेताः मामा प्रजासृदतपश्चर मङ्गलायेत्याचष्टतं कमलभू भवदीरितात्मा तस्यात सर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिरः क्रतुमुनिः पुलः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्मादिकानि विसृजन्नत कर्दमञ्च वाणीं विधाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्भूतितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विरराम तमो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन्निजाननगणा चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमत देहमजो विभज्य स्त्रीपुंसभावमभजन्मनु तद्वधूभ्याम् ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं गोविन्द मारुतपुरेश निरुन्धिरोगान् इति श्रीमन्नारायणीये सृष्टिवैविध्यवर्णनं नाम दशमं दशकं समाप्तम्
नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ एकादशं दशकं सनकादीना वैकुण्ठप्रवेशवर्णनं जय विजयशापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं च क्रमेण सर्गे परिवर्धमाने कदापि दिव्यासनकादयस्ते भवद्विलोकाय विकुण्ठलोकं प्रपेदिरे मारुतमन्दिरेश मनोज्ञनैश्रेयसनकाननाद्यै अनेकवापि मणिमन्दिरैश्च अनोपमन्तं भवतो निकेतं मुनीश्वराः प्रापुरतीतकक्ष्याः भवद्दिदृक्षून् भवनौ विवीक्षून् द्वास्तौ जयस्तान् विजयोऽप्यरुन्धाम् तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवान् दैत्यगतिं भजेतम् यति प्रशप्तौ भवदाश्रयौ तौ हरिस्मृतिर्नोस्त्विति नेमतुस्तान् तदेददाग्नाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरां सार्पितचारुबाहुः आनन्दयंस्तानभिराममूर्त्य प्रसाद्य गीर्भिस्तुवतो मुनीन्द्रान् अनन्यनाथावत पार्षदौ तौ संरम्भयोगेन भवैस्त्रिभिर्माम् उपेतमित्यात कृपण्यगाधीः त्वदीयभृत्यावत काश्यपातौ सुरारिवीरा विदितौ दितौ द्वौ सन्ध्या समुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाविपान्यौ हिरण्यपूर्वः कशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भुवन्नाथमशेषलोकं रुषान्यरुन्धान् निजवासनान्धौ तयोर्हिरण्याक्ष महासुरेन्द्रः रणाय धावन्ननवाप्तवैरे भवत्प्रियायां क्षां सलिले निमज्य चचार गर्वाद्विनदन् गदावान् ततो जलेशा सदृशं भवन्तं निशम्य बभ्राम गवेषयंस्त्वां भक्त्यैकदृश्यः स कृपानिधे त्वं निरुन्धिरोगान् मरुदालयेश इति श्रीमन्नारायणीये सनकादीनां वैकुण्ठप्रवेशवर्णनं जय विजयशापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं न चेति एकादशं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ द्वादशं दशकं वराहावतारवर्णनं भूम्युद्धरणवर्णनं च स्वायम्भुवो मनुरतो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नां स्रष्टारमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजासृदति मय्यवनिर्निमग्ना स्थानं सरोजभव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः अम्बोरुहाक्ष तव पादयुगौ व्यचिन्तेत् हा हा विभो जलमहन्यपिबं पुरस्तात् अद्यापि मज्जति मही किमहं करोमि इत्थन्त्वदङ्घ्रियुगलं शरणय्यतोऽस्य नासापुटात् समभव शिशुकोलरूपी वपुरुत्पतितः पुरस्तात् भूयोत कुम्भिसदृशः समजृम्भथास्त्वम् अभ्रेथताविदमुदीक्ष्य भवान्तमुच्चैः विस्मेरतौ विधिरगात् सह सूनुभिः स्वैः कोऽसावचिन्त्य महिमा किटिरुत्थितो मे
नासापुटात् किमु भवेदजितस्य माया इत्थौ विचिन्तयति धातरि शैलमात्रः सद्यो भवन् किल जगर्जित घोर घोरम् तन्ते निनादमुपकर्ण्य जनस्तपस्ताः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तम् तत्स्तोत्रहर्षुलमना परिणद्य भूयुः तोयाशयौ विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवालधिरवाङ्मुखघोरघोणः तूर्णप्रदीर्ण जलदः परिगूर्णदक्ष्णा स्तोत्रोन्मुनीन् शिशिरयन्नवतेरितत्वम् अन्तर्जलन्तदनु सङ्कुलनक्रचक्रम् भ्राम्यत्तिमिङ्गिलकुलङ्कुलशोर्मिमालम् आविश्य भीषणरवेण रसातलस्थान् आकम्पयन् वसुमतीं मगवेशयस्त्वम् दृष्ट्वा तदैत्यहतकेन रसातलान्ते संवेशितां झटिति कोटिकिटिर्विभो त्वम् आपातुकान् विगणय्य सुरारिखेटान् दंष्ट्राङ्कुरेण वसुधा मदधा सलीलम् अभ्युद्धरन्नतधरान् दशनाग्रलग्नं मुस्ताङ्कुराङ्कित इवाधिकपीवरात्मा उद्धूत घोरसलिला जलधेरुदञ्चन् क्रीडावराह वपुरीश्वर पाहि रोगात् इति श्रीमन्नारायणीये वराहावतारवर्णनं भूम्युद्धरवर्णनं चेति 12 दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ 13 दशकं हिरण्याक्षवधवर्णनम्। हिरण्याक्षं तावद्वरद भवदन्वेषणपरं चरन्तं संवार्ते पयसि निजजङ्घा परिमिते भवद्भक्त्यो गत्वा कपटपटुधीर्नारदमुनिः शनैरोचे नन्दन् धनुजमपि निन्दन् स्तव बलम् समायावे विष्णोर्हरति भवदीया वसुमतीं प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासौकासविति स मुनिना दर्शितपथः भवन्तं सम्प्रापद्धरणिधरमुद्यन्तमुदकात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुर्रुक्तैर्विन्द्यतां दितिसुतमवज्ञाय भगवन् महीं दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुदयुङ्क्ता मृधविधौ गदापाणौ दैत्ये त्वमपि हि गृहीतो नत्तगदः नियुद्धेन क्रीडन् घटघटरोद्घुष्टवियता रणालोकौत्सुक्यान् मिलति सुरसङ्घे द्रुतममुं निरुन्ध्या सन्ध्यातः प्रथममिति धात्रा जगदिशे गदोन्मध्ये तस्मिन् मस्तव खलु गदायां दितिभुवः गदाघातोद्भूमौ झटिति पतितायामहः भोः मृदुस्मेरास्तस्यौ धनुजकुलनिर्मूलनचणं महाचक्रं स्मृत्वा करभुवि दधानो रुरुचिषे ततः शूलङ्कालप्रतिमऋषि दैत्ये विसृजति त्वयि छिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु विदुतं स्वां समतनोत् गलन्माये मायस्त्वयि किल जगन्मोहनकरीः भवच्चक्रा ज्योतिष्कणलवनिपातेन विधुते ततो मायाचक्रे वितत घनरोषां धमनसम् गरिष्ठाभिर्मुष्टि
प्रहृतिभिरभिघ्नन्तमसुरं स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधिः महाकाय सोऽयं तव चरणपातप्रमथितः गलद्रक्तो वक्त्रादपतदृशभिः श्लाघितहतिः तदा त्वामुद्दामप्रमदभरविद्योतिहृदयाः मुनीन्द्राः सान्द्राभिस्तुतिभिरनुवनध्वरतनुम् त्वचिच्छन्दो रोमस्वपि कुशगणश्चक्षुषि घृतम् चतुर्होतारोङ्घ्रौ सृग्रपि वदने चोदरयिडा ग्रहा जिह्वायां ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यौ वरदगलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखैरोमोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुखरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनं नाम त्रयोदशं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ चतुर्दशं दशकं कपिलोपाख्यानम्। समनुस्मृततावकङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्म निजमन्तरमन्तराय हीनं चरितं ते कथयन् सुखन्निनाय समये खलु तत्र कर्दमाख्यः द्रुहिणच्छाय भवस्तदीय वाच धृतसर्गरसो निसर्गरम्यं भगवन्स्त्वामयुतं समासिषेवे गरुडोपरि कालमेघकर्मं विलसत्केलिसरोजपाणिपद्मं हसितोलसिताननौ विभो त्वं वपुराविष्कुरुषे स्म कर्दमाय स्तुवते पुलकावृताय तस्मै मनुपुत्रीं दयितां न वापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुशतरूपया महिष्य गुणवत्या सुतया च देवहूत्या भवदीरितनारदोपदिष्टः समगात् कर्दमागति प्रतीक्षम् मनुनोपहृतां च देवहूतिं तरुणी रत्नमवाप्य कर्दमोऽसौ भवदर्चन निवृतोऽपि तस्यां दृढशुश्रूषणया ददौ प्रसादं सपुनस्त्वदुपासनप्रभावात् दयितः कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देवपतेषु देवहूत्या शतवर्षमथो व्यतीत्य सोऽयं नवकन्यः समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ताहितकृत्वज्जननोत्सुकोऽन्यवासीत् निजभर्तृगिरा भवन्निषेव निरतायामत देवहूत्यां कपिलस्त्वमजायथा जनानां प्रथयिष्यन् परमात्मतत्त्वविद्या वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मकवायुमन्दिरे त्वरितं त्वं परिपाहि मां गदौघात् इति श्रीमन्नारायणीये चतुर्दशं दशकं कपिलोपाख्यानं नाम चतुर्दशं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ पञ्चदशं दशकं कपिलोपदेशः। मतिरिह गुणसक्ता बन्धकृत्वेषसक्ता
स्वमृतकृतपरुन्धे भक्तियोगस्तु शक्तिं महदनुगमलभ्या भक्तिरेवत्र साध्या कपिलतनुर्तित्वं देवहूत्यै प्रकृतिमहदहङ्कारश्च मात्राश्च भूतान्यपि हृदपि दशाक्षी पुरुषः पञ्चविंशः इति विदितविभागो मुच्यते सौ प्रकृत्या कपिलतनुरिति त्वं देवहूत्यैन्यगादीः प्रकृतिगुणौघैर्न जन्म्यते पूरुषोऽयं यदि तु सजति तस्यां तद्गुणास्तं भजेरन् मदनुभजन तत्त्वलोचनैः साप्यपेयात् कपिलतनुरिति त्वं देवहूत्यैन्यगादीः विमलमतिरुपातैरासनैर्दैमदङ्गं गरुडसमधिरूढं दिव्यभूषयुधाङ्कं रुचितुलिततमालं शीलयेतानुवेलं कपिलतनुरिति त्वं देवहूत्यैन्यगादीः मम गुणगणलीलकर्ण्यै कीर्तनाद्यैः मयि सुरसरिदो गप्रख्यचित्तानुवृत्तिः भवति परमभक्तैः साहि मृत्योर्विजेते कपिलतनुरिति त्वं देवहूत्यैन्यगादीः अहः बहुलहिंसा चञ्चितार्थैः कुटुम्बं प्रतिदिनमनुपुष्णं स्त्रीजितो बाललाले विशति गृहसक्तो यातनं मय्यभक्तः कपिलतनुरिति त्वं देवहूत्यैन्यगादीः युवति जठरखिन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोधपीडयोल्लङ्घ्य बाल्यं पुनरपि बत मुह्यत्येव तारुण्यकाले कपिलतनुरिति त्वं देवहूत्यैन्यगादीः पितृसुरगणयाजि धार्मिको यो गृहस्थः स च निपतति काले दक्षिणोद्भोपगामी मयि निहितमकामं कर्म तोदक्पदार्थं कपिलतनुरिति त्वं देवहूत्यैन्यगादीः इति सुविदितवेद्यां देवहे देवहूतिं कृतनितिमनुगृह्य त्वं गतो योगिसङ्घैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थौ वर्तसे प्रागुदीच्यां परम किमु बहुक्त्या त्वत्पदाम्भोजभक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं त्वद्विधूयामयान्मे गुरुपवनपुरेश त्वय्युपादत्स्व भक्तिम् इति श्रीमन्नारायणीये कपिलोपदेशन्नाम पञ्चदशं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ षोडशं दशकं नरनारायणावतारवर्णनं दक्षयागवर्णनं च। दक्षो विरिञ्च तनयोतमनुस्तनूजां लब्ध्वा प्रसूतिमिह षोडश चापकन्याः धर्मे त्रयोदश ददौ पितृषुर्स्वधां च स्वाहा भविर्भुजि सतीं गिरिशे त्वदंशे मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तं नारायणं नरसकं महितानुभावम् यज्जन्मनि प्रमुदिताः कृततोर्यघोषाः पुष्पोत्करान् पवृषुर्नुनुहुः सुरौघाः दैत्यं सहस्रकवचं कवचैपरीतं सहस्रवत्सरतपः समराभिलव्यैः पर्याय निर्मित तपः समरौ भवन्तौ शिष्ट्यैककङ्कटममुन्यहतां सलीलम् अन्वाचरन्नुपदिशन्नपि मोक्षधर्मं त्वं भ्रातृमान् बदरिकाश्रममध्यवात्सीः शक्रोतते शमतपोबलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिघाय मारम् कामो वसन्तमलयानिलबन्धुशाली कान्ताकटाक्षविशिखैर्विकसद्विलासैः
विद्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वां भीतस्त्वयात जगदे मृदुहासभाज भीत्यालमङ्गज वसन्त सुराङ्गनावः मन्मानसं त्विह जुषध्वमिति ब्रुवाणः त्वविस्मयेन परितस्तुवतामथैषां प्रादर्शयस्व परिचारककातराक्षीः सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलैः किल मोहमापुः दत्तान्त्वयच्च जगृहुस्तपैर्य सर्वासि गर्वशमनीं पुनरुर्वशीं ताम् दृष्ट्वो वशीं तव कथां च निशम्य शक्रः पर्याकुलो जनिभवन् हिमामवर्षात् एवं प्रशान्तरमणीयतरावतारात् त्वत्वोधिको वरद कृष्णतनुस्तमेव दक्षस्तु धातुरतिलालनया रजोन्धः नात्यधृतस्त्वयि च कष्टमशान्तिरासेत् येन व्यरुन्ध स भवत्तनुन्नमेव शर्वं यज्ञे च वैरपिशुने स्वसुताव्यमानेत् क्रुद्धेशमर्दितमखः सतकृत्तशीर्षः देवप्रसादितः राधतलब्धजीवः त्वत्पूरितक्रतुवरः पुनरापशान्तिं सत्वं प्रशान्तिकर पाहि मरुत्पुरेश इति श्रीमन्नारायणीये नरनारायणावतारवर्णनं दक्षयागवर्णनं चेति षोडशं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते, नारायणाखिल गुरो भगवन्नमस्ते। अथ सप्तदशं दशकं ध्रुवचरितवर्णनम्। उत्तानपाद्रनृपतेर्मनुनन्दनस्य जाया बभूव सुरचिर्नितरामभीष्ट अन्या सुनीतिरिति भर्तुरनादृता सा त्वामेव नित्यमगति शरणं गताभूत् अङ्केऽपि तु सुरुचिपुत्रकमुत्तमन्तं दृष्ट्वा ध्रुवः किल सुनीतिसुतोऽधिरुक्ष्यन् आचिक्षिपे किल शिशुः सुतरां सुरुच्य दुःसन्त्यजा खलु भवद्विमुखैरसूय त्वन्मोहिते पितरि पश्यति दारवश्ये दूरं दुरुक्तिनिहतः स गतो निजाम्बां सापि स्वकर्मगतिसन्तरणाय पुंसां त्वत्पादमेव शरणं शिशवे शशंस आकर्ण्यसोऽपि भवदर्चन निश्चितात्मा मानिनिरेत्य नगरात् किल पञ्चवर्षः सन्दृष्टनारद निवेदित मन्त्रमार्गः त्वामारराध तपसा मधुकाननान्ते ताते विषण्णहृदये नगरीङ्गतेन श्रीनारदेन परिसान्त्वितचित्तवृत्तौ बालस्त्वदर्पितमनाः क्रमवर्धितेन निन्ये कठोरतपसा किल पञ्चमासान् तावत् तपोबलनिरुच्छ्वसिते दिगन्ते देवार्तितस्वमुदयत् करुणाद्रचेताः त्वद्रूपचित्रसनिलेन मतेः पुरस्तात् आविर्बभूवित विभो गरुडाधिरूढः त्वद्दर्शनप्रमदभारतरङ्गितं दृग्भ्यां निमग्नमिव रूपरसायने ते तुष्टुषमाणमवगम्य कपोलदेशे संस्पृष्टवानसि दरेण तथादरेण तावत् विबोध विमलं प्रणुवन्तमेनम् आभाषतास्त्वमवगम्य तदीय भावं राज्यं चिरन् समनुभूय भजस्व भूयः सर्वोत्तरं ध्रुवपदौ विनिवृत्तिहीनम् इत्योचिषि त्वयि गते नृपनन्दनोऽसौ आनन्दिताखिल जनो नगरीमुपेतः
रेमे चिरं भवदनुग्रहपूर्णकामः ताते गते च वनमादृतराज्यभारः यक्षेण देवनिहते पुनरुत्तमेऽस्मिन् यक्षैः स युद्धनिरतो विरतो मनोक्त्या शान्त्या प्रसन्नहृदया धनदादुपेतात् त्वद्भक्तिमेव सुदृढामवृणोन्महात्मा अन्ते भवत् अन्ते भवत्पुरुषनीतविमानयातः मात्रा समं ध्रुवपदे मुदितो यमास्ते एवं स्वभृत्य जनपालनलोलधीस्त्वं वातालयाधिपनिरुन्धि ममामयौघान् इति श्रीमन्नारायणीये ध्रुवचरितवर्णनं नाम सप्तदशं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अथ अष्टादशं दशकं पृथुचरितवर्णनम्। जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुतः सवेन नाम तद्दोषौ व्यतितमतिः स राजवर्यः त्वत्पादे निहितमनावनङ्गतोऽभूत् पापोऽपि क्षितितलपालनाय वेनः पौराध्यैरुपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययन्यौरौचेत् सम्प्राप्ते हितखतनाय तापसौघे मत्तोऽन्यो भुवनपतिर्न कश्चनेते त्वनिन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनायि वेनः तन्नाशात् खलजन्नभिरुक्तैर्मुनीन्द्रैः तन्मात्रच्चिरपरिरक्षिते तदङ्गे त्यक्तागे परिमथिता दथोरुदण्डात् दोर्दण्डे परिमथिते त्वमाविरासीः विख्याताः पृथुरुति तापसोपदिष्ट्यैः सूताद्यै परिणुत भावि भूरि वीर्यः वेनार्त्या कबलित सम्पदन् धरित्रे आक्रान्ता निज धनुषा समामकार्षीः भूयस्तान् निज कुल मुख्य वत्सयुक्तैः देवाद्यै समुचित चारुभाजनेषु अन्यादीनभिलषितानि यानि तानि स्वच्छन्दं सुरभितनु मधुदुहस्त्वम् आत्मानै यजति मखैस्त्वयि त्रिधामन् आरब्धे वाजिमेधयागे स्पर्धालुशतमकयेत्यनीच वेषः हृत्वा शन्तवतनयात् पराजितो भूत् देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौ तं मुनिवरमण्डले जुहोषौ रुन्धाने कमलभवे क्रतौ समाप्तौ साक्षात् त्वं मधुरिपुमैक्षथा स्वयं स्वम् तद्दत्तौ वरमुपलभ्य भक्तिमेकां गङ्गा ते विहितपदः कदापि देव शत्रस्तं मुनिनिवहं हितानि शंसन् ऐक्षिष्टासनकमुखान् मुनीन् पुरस्तात् विज्ञानं सनकमुखादितं दधानः स्वात्मानं स्वयमगमो वनान्तसेवी तत्तादृक् पृथुवपुरीश स्वत्परं मे रोगौघं प्रशमय वातगेहवासिन् इति श्रीमन्नारायणीये पृथुचरितवर्णनं नाम अष्टादशं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अथ एकोनविंशं दशकं प्राचेतसकथानुवर्णनम्। पृतोस्तु नप्ता पृथुधर्मकर्मटः प्राचीनबर्हिर्युवतौ शतद्रुतौ प्रचेतसो नाम सुचेतसा
सुचेतसः सुतानजीजनत्तत्करुणाकुरानिव पितुस्सिसृक्षा निरतस्य शासनात् भवत्तपस्याभिरता दशापि ते पयोनिधिं पश्चिममेत्य तत्तटे सरोवरं सन्ददृशुर्मनोहरम् तदा भवत्तीर्थमिदं समागतः भवो भवत्सेवकदर्शनादृतः प्रकाशमासाद्य पुरः प्रचेतसाम् उपादिशद्भक्ततमस्तवस्तवम् स्तवन् जपन्तस्तममि जलान्तरे भवन्तमासे विशतायुतं समाः भवत्सुखास्वादरसादमीश्वियान् बभूव कालो ध्रुववन्न शीघ्रत तपोभिरेषामतिमात्रवर्धिभिः स यज्ञहिंसां निरतोऽपि पावितः पितापि तेषां गृहयातनारद प्रदर्शितात्मभवदात्मता ययौ कृपाबलेनैव पुरः प्रचेतसां प्राकाशमागाः पतगेन्द्रवाहनः विराजिचक्रादिवरायुधांशुभिः भुजाभिरष्टा विरदं चितद्युतिः प्रचेतसां तावदया च तामपि त्वमेव कारुण्यभराध्वरानदाः भवद्विचिन्तापि शिवाय देहिनां भवत्वसरौ रुद्रनुतिश्च कामद अवाप्य कान्तन्तनयामहीरुहां तया रमध्वन् दशलक्षवत्सरीं स्तुतो सुतोस्तु दक्षो ननु तत्क्षणाच्च मां प्रयास्यते ते न्यगदो मुदैवतान् ततश्च ते भूतलरोधिनस्तरून् क्रुधा दहन्तो द्रुहिणेन वारिताः द्रुमैश्च दत्तान् तनयामवाप्यतां त्वदुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षं च सुतं कृताध्वराः प्रचेतसो नारदलब्धया धिया अवापुरानन्दपदं तथाविदः त्वमेष वातालयनाथ पाहि माम् इति श्रीमन्नारायणीये प्राचेतसकथानुवर्णनं नाम एकोनविंशं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ विंशतितमं दशकं वृषभयोगीश्वरचरितवर्णनम् प्रियव्रतस्य प्रियपुत्र भूतादाग्निद्रराजा दुदितो हि नाभिः त्वां दृष्टवान् निष्टदमिष्टिमध्ये तवैव तुष्ट्यै कृतयज्ञकर्म अभिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञा स्वतुल्यं सुतमर्त्यमानः स्वयं जनिष्येऽहमिति ब्रुवाणः तिरोददा बर्हिषि विश्वमूर्ते नाभिप्रियाय मत मेरुदेव्यां त्वमंशसतो भूवृषभाभिधानः आलोकसामान्यगुणप्रभावः प्रभाविताशेषजनप्रमोदः त्वयि त्रिलोके भृतिराज्यभारं निधाय नाभिः सह मेरुदेव्या तपोवनं प्राप्य भवन्निषेवी गतः किलानन्दपदं पदन्ते इन्द्रस्त्वदुत्कुर्षकृतादमर्षाद्ववर्ष नास्मिन्न जनाभवर्षे यदा तदा त्वन्निजयोगशक्त्या स्ववर्षमेन व्यदधासु वर्षम् जितेन्द्र दत्तां कमनीं जयन्तीम् अधोत्वहन्मातरताशयोऽपि आजीजनस्तत्र शतन्तनोजान् येषां क्षितेशो भरतोऽग्रजन्म न वा भवन् योगिवरा न वान्ये त्वपालयन् भारतवर्षखण्डान् सैकत्वशीतिस्तव शेषपुत्राः तपोबलात् भूसुरभूय मीयुः
उक्त्वा सुतेभ्यो उक्त्वा सुतेभ्योऽथ मुनीन्द्रमध्ये विरक्तिभक्त्यान्वितमुक्तिमार्गम् स्वयं गतः पारमहंस्यवृत्तिम् अधा जडोन्मत्तपिशाचचर्याम् परात्मभूतोऽपि परोपदेशम् कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचार कृत्स्ना महीमहीनात्मरसाभिलीनः शयोव्रतङ्गो मृगकाकचर्यां चिरञ्चिरन्नाप्यपरं स्वरूपं दवाहृताङ्गः कुटकाचले त्वं तापान् ममापाकुरुवातनाथ इति श्रीमन्नारायणीये वृषभयोगीश्वर चरितवर्णनं नाम विंशतितमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ एकविंशतितमं दशकं जम्बूद्वीपादिषु भगवदुपासना प्रकारवर्णनम् मध्योद्भवे भुव इलावृत नाम्नि वर्षे गौरी प्रधानवनिता जनमात्र भाजे शर्वेण मन्त्रनुतिभिः समुपास्यमानं सङ्कर्षणात्मकमधीश्वर संश्रये त्वाम् भद्रश्वनामक इलावृत पूर्ववर्षे भद्रश्वभिः परिणूयमानम् कल्पान्तगूढनिगमोद्धरणप्रवीणं ध्यायामि देवहयशीर्षतनुं भवन्तम् ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमाणम् उत्तुङ्गशान्तधवलाकृतिमेकशुद्धज्ञानप्रदन्नरहरिं भगवन् भवन्तम् वर्षे प्रतीचे ललितात्मनि केतुमाले लीलाविशेषललितस्मितशोभनाङ्गम् लक्ष्म्या प्रजापतिसुतैश्च निषेव्यमाणम् तस्य प्रियाय धृतकामतनुं भजे त्वाम् रम्येऽप्युदेचि खलु रम्यकनाम्नि वर्षे तद्वर्षनाथमनुवर्य सपर्यमाणम् भक्तैकवत्सलममत्सररुत्सुभान्तं मत्स्याकृतिं भुवननाथ भजे भवन्तम् वर्षं हिरण्मय समाह्वय मौतराहम् आसीनमद्रिधृति कर्मठकामठाङ्गम् संसेवते पितृगणप्रवरोर्यमायं तन्त्वां भजामि भगवन् परचिन्मयात्मन् किञ्चोत्तरेषु कुरुषु प्रियया धरण्या संसेवितो महितमन्त्रनुतिप्रभेदैः दंष्ट्राग्रगृष्टघनपृष्ठगरिष्ठवर्ष्मा त्वं पाहि विज्ञनुत यज्ञवराहमूर्ते यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाज सीताभिराम परमाद्भुत रूपशाली रामात्मकः परिलसन् परिपाहि विष्णु श्रीनारदेन सह भारतखण्डमुख्यैः त्वं साङ्ख्ययोगनुतिभिः समुपास्यमानः आकल्पकालमिह साधु जनाभिरक्षे नारायणो नरसखः परिपाहि भूमन् प्लाक्षेर्करूपमयि शाल्मलयिन्दुरूपं द्वीपे भजन्ति कुशनामनिवह्निरूपं क्रौञ्चे भूरूपमथ वायुमयं च शाके त्वां ब्रह्मरूपमपि पुष्करनाम्नि लोकाः सर्वै ध्रुवादिभिरुडुप्रकरैर्ग्रहैश्च पुच्छादिकेष्ववयवेष्टभिकल्प्यमानैः त्वं शिंशुमारवपुषा महतामुपास्यः सन्ध्यासुरुन्धि नरकं मम सिन्धुशायिन् पातालमूलभुवि शेषतनुं भवन्तम्
लोलैककुण्डलविराजिसहस्रशीर्षं नीलाम्बरं धृतहलं भुजगाङ्गनाभिः जुष्टं भजे हरगदान् गुरुगेहनाथ। इति श्रीमन्नारायणीये जम्बूद्वीपादिषु भगवदुपासना प्रकारवर्णनं नाम एकविंशतितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ द्वाविंशतितमं दशकम् अजामिलोपाख्यानम्। अजामिलो नाम महिषुरः पुराचरन् विभो धर्मपथान् गृहाश्रमे गुरोर्गिरा काननमेत्य दृष्टवान् सुधृष्टशीलां कुलटां मदाकुलां स्वतः प्रशान्तोऽपि तदा हृताशयः स्वधर्ममुत्सृज्य तया समारमन् अधर्मकारी दशमे भवन् पुनः दधौ भवन्नामयुते सुते रतिं समृत्युकाले यमराज किङ्करान् भयङ्करास्त्रीनभिलक्षयन् भिया पुरामनाक् त्वत्स्मृतिवासना बलात् जुहावनारायण नामकं सुतम् दुराशयस्यापि तदा त्वन्निर्गतत्वदीयनामाक्षरमात्रवैभवात् पुरोभिपेतुर्भवदीयपार्षदाः चतुर्भुजः पीतपटा मनोरमाः अमुञ्च सम्पाश्य विकर्षतो भटान् विमुञ्चतेत्यारुरुदुर्बलादमे निवारितास्ते च भवज्जनैस्तदा तदीयपापन्निखिलन्यवेदयन् भवन्तु पापानि कथन्तु निष्कृते कृतेऽपि भोदण्ड नमस्ति पण्डिताः न निष्कृतिः किं विदिता भवादृशं यति प्रभो त्वत्पुरुषा बभाषिरे श्रुतिस्मृतिभ्यः विहिता व्रतादयः पुनन्ति पापन्न लुलन्ति वासनाम् अनन्तसेवा तु निकृन्तति द्वये येते प्रभो त्वत्पुरुषा बभाषिरे अनेन भोजन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिः कृता यदग्रहीणान् भयकुलो हरे येते प्रभो त्वत्पुरुषा बभाषिरे नृणाम बुद्ध्यापि मुकुन्द कीर्तनं दहत्यघौघान् महिमास्य तादृशः यथाग्निरेधांसि यथौषधं गदान् येति प्रभो त्वत्पुरुषा बभाषिरे इति रीत्यैर्याम्यभटैरप्याश्रिते भवद्भटानां च गणे तिरोहिते भवस्मृतिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवद्भटैरसौ स्वकिङ्करा वेदन शङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्या न शिशिक्षदुच्छकैः सदेव वातालयनाथ पाहि माम् इति श्रीमन्नारायणीये अजामिलोपाख्यानं नाम द्वाविंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ त्रयोविंशतितमं दशकं दक्षचरितं चित्रकेतूपाख्यानं च प्राचेतसस्तु भगवन्नपरो हि दक्षः त्वत्सेवनौ व्यधितसर्गविवृद्धिकामः आविर्बभूवित तदा लसदष्टबाहुः तस्मै वरं ददिततां च वधूमसिग्नीम् तस्यात्मजातस्य युतामीश पुनः सहस्रं श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासमृषये समुमोच शापं भक्तोत्तमसृषिनुनुग्रहमेव मेने
षष्ट्या तत्तो दुहितृभिसृजतः कुलौघान् दौहित्रसूनुरत तस्य स विश्वरूपः त्वत्स्तोत्रवर्मितमजापयदिन्दमाजौ देवत्वदीयमहिमा खलु सर्वजैत्रः प्राक्षूरसेन विषये किल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिरसः प्रभावात् लब्ध्वैकपुत्रमथ तत्र हते सपत्नी सङ्गैरमुख्यदवशस्तव माययासौ तन्नारदस्तु सममङ्गिरसादयालुः सम्प्राप्य तावदुपदर्श सुतस्य जीवम् कस्यास्मि पुत्र इति तस्य गिरा विमोहं त्यक्त्वा त्वदर्चन विधौ नृपतिन्ययुङ्क्त स्तोत्रं च मन्त्रमपि नारदोत लब्ध्वा तोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपतितां स हि सप्तरात्रे लब्ध्वाप्यकुण्ठमतिरन्वभजद्भवन्तम् तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुतिसिद्धगणावृतेन प्रादुर्भवन्न चिरतो नुतिभिः प्रसन्नः दत्त्वा दत्त्वात्मतत्त्वमनुगृह्य तिरोदधाथ त्वद्भक्तमौलिरतसोऽपि च लक्षलक्षं वर्षाणि हर्षुलमना भुवनेषु कामम् संगापयन् गुणगणं तव सुन्दरीभिः संगातिरेकरहितो ललितं चचार अत्यन्तसङ्गविलयाय भवत्प्रणुन्नः नूनं सरूप्य गिरिमाप्य महत्समाजे निःशङ्कमङ्ककृतवल्लभमङ्गजारिं तं शङ्करं परिहसन्नु मयाभिषेपे निःसम्भ्रमस्त्वयमयाजितशापमोक्षः वृत्तासुरत्वमुपगम्य सुरेन्द्रयोधे भक्त्यात्मतत्त्वकथनैः समरे विचित्रं शत्रोरपि भ्रममपास्य गतः पदन्ते त्वत्सेवनेन दितिरिन्द्रवधोद्यतापि तान् प्रत्युतेन्दसुहृदो मरुतोऽभिलेभे दुष्टाशयेऽपि शुभदैव भवन्निषेव तत्तादृशस्त्वमवमां पवनालयेश इति श्रीमन्नारायणीये दक्षचरितं चित्रकेतुपाख्यानं चेति त्रयोविंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते।